पञ्चदश सर्गः ऋष्यशृङ्गेण राज्ञो दशरथस्य पुत्रेष्टियज्ञस्य आरम्भो देवानां प्रार्थनया ब्रह्मणा रावणवधोपायस्य अनुसन्धानं भगवता विष्णुना देवानाम् आश्वासनम् मेधावी तु ततो ध्यात्वा सकिञ्चिदिदमुत्तरं लब्धसंज्ञस्ततस्तन्तो वेदज्ञो नृपमब्रवीत् इष्टिन्ते हंकरिष्यामि पुत्रीयां पुत्रकारणात् अथर्वशिरसि प्रोक्तैर् मन्त्रैः सिद्धां विधानतः ततप्राक्रमदिष्टिन्तां पुत्रीयां पुत्रकारणात् जुहावाग्नौ च तेजस्वी मन्त्रदृष्टेन कर्मणा ततो देवाः स गन्धर्वाः सिद्धाश्च परमर्षयः भागप्रतिग्रहार्थं वै समवेता यथा विधि ताः समेत्य यथा न्यायं तस्मिन् सदसि देवताः अब्रुवन् लोककर्तारं ब्रह्माणं वचनं ततः भगवंस्त्वत्प्रसादेन रावणो नाम राक्षसः सर्वान्नो बाधते वीर्यान् छासितुं तन्न शक्नुमहं त्वया तस्मै वरो दत्तः प्रीतेन भगवंस्तदा मानयन्तश्च तन्नित्यं सर्वन्तस्य क्षमामहे उद्वेजयति लोकांस्त्रीन् उच्छ्रतान् द्वेष्टिदुर्मतिः शक्रं त्रिदशराजानं प्रदर्शयितुमिच्छति ऋषीन् यक्षांस गन्धर्वान् ब्राह्मणानसुरांस्तथा अतिक्रामति दुर्धर्षो वरदानेन मोहितः नैनं सूर्यप्रतपति पार्श्वे वाति न मारुतः चलोर्मिमाली तं दृष्ट्वा समुद्रोऽपि न कम्पते तन्महन्नो भयं तस्माद् राक्षसात् घोरदर्शनात् वधार्थं तस्य भगवन्नुपायं कर्तुमर्हसि एवमुक्तसुरैः सर्वैश्चिन्तयित्वा ततो ब्रवीत् हन्तायं विदितस्तस्य वधोपायो दुरात्मनः तेन गन्धर्वयक्षाणां देवतानां च रक्षसाम् अवध्योऽस्मीति वागुक्ता तथेत्युक्तं च तन्मया नाकीर्तयदवज्ञानात् तद्रक्षो मानुषास्तदा तस्मात् समानुषाद्वध्यो मृत्युर्नान्योऽस्य विद्यते एतच्छ्रुत्वा प्रियं वाक्यं ब्रह्मणा समुदाहृतं देवा महर्षयः सर्वे प्रहृष्टास्ते भवंस्तदा एतस्मिन्नन्तरे विष्णोरुपयातो महाद्युतिः शङ्खचक्रगदापाणिः पीतवासा जगत्पतिः वैनतेयं समारुह्य भास्करस्तोयदं यथा तप्तहाटककेयूरो वन्द्यमानस्सुरोत्तमैः ब्रह्मणा च समागत्य तत्र तस्थौ समाहितः तमब्रुवन् सुराः सर्वे समभिष्टोय सन्नताः त्वां नियोक्ष्यामहे विष्णो लोकानां हितकाम्यया राज्ञो दशरथस्य त्वम् अयोध्याधिपतिर्विभो धर्मज्ञस्य वदान्यस्य महर्षिसमतेजसः अस्य भार्या श्रुतिस्त्रिषु ह्रीश्रीकीर्त्युपमासु च विष्णो पुत्रत्वमागच्छ कृत्वात्मानं चतुर्विधं तत्र त्वं मानुषो भूत्वा प्रवृद्धं लोककण्टकम् अवध्यं दैवतैर्विष्णो समरे जहि रावणं सहि देवांस गन्धर्वान् सिद्धांश्च ऋषिसत्तमान् राक्षसो रावणो मूर्खो
वीर्योद्रेकेण बाधते ऋषयश्च ततस्तेन गंधर्वाप्सरसस्तथा क्रीडन्तो नंदनवने रौद्रेण विनिपातिताः वधार्थं वयमायाताः तस्य वै मुनिभिः सह सिद्धगंधर्वयक्षाश्च ततस्त्वां शरणं गताः त्वं गतिः परमा देव सर्वेषां परन्तप वधाय देव शत्रूणां नृणां लोके मनः कुरु एवं स्तुवन्तु देवेशो विष्णुस्त्रिदश पुंगवः पितामहपुरोगास्तान् सर्वलोक नमस्कृतः अब्रवीत् त्रिदशान् सर्वान् समेतान् धर्म संहितान् भयं त्यजत भद्रं वो हितार्थं युधिरावणं सपुत्र पौत्रं सामात्यं समन्त्रिज्ञाति बांधवं हत्वा क्रूरं दुराधर्षं देवर्षीणां भयावहं दशवर्ष सहस्राणि दशवर्ष शतानि च वत्स्यामि मानुषे लोके पालयन् पृथिवीमिमां एवं दत्त्वा वरं देवो देवानां विष्णुरात्मवान् मानुष्ये चिन्तयामास जन्मभूमिमथात्मनः ततः पद्मपलाशाक्षः कृत्वात्मानं चतुर्विधं पितरं रोचयामास तदा दशरथं नृपं ततो देवर्षिगन्धर्वाः सरुद्राः साप्सरोगणाः स्तुतिभिर्दिव्यरूपाभिस्तुष्टुवुर्मधुसूदनं तमोद्धतं रावणमोग्रतेजसं प्रवृद्धदर्पं त्रिदशेश्वरद्विषम् वीरावणं साधुतपस्विकण्टकं तपस्विनामोद्धरतं भयावहम् तमेव हत्वा सबलं सबान्धवं वीरावणं रावणमुग्रपौरुषम् स्वर्लोकमागच्छ गतज्वरश्चिरं सुरेन्द्रगुप्तं गतदोषकल्मषम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे पञ्चदश सर्गः नमः संस्कृताय।